ब्रह्मणा चंद्रमा चूर्णीकृतम्। तो तच्चूर्णीभूतं चंद्रमा इव भवति विकासी जाति कुसुमोत्करन्ति भगवत्या या पुष्पांजलिः समर्प्यते सा पुष्पांजलिः जाति कुसुमानाम् उत्करः अर्थात येषां समूहः भवति। किन्तु अत्र यामिनी दिवसतूलजृम्भणं तत्र यामिनी दिवस इत्यादिषु तत्र चंद्रे कलंकः प्रसिद्धः भगवत्याः मुखमण्डलं तु निष्कलंकम् और तत्र हानिवृद्धिरपि न भवति। और यामिनी दिवस इत्यादि येषां सन्धिस्थाने तत्र कार्पासवत् यद्वा गमनं यस्मिन् तत्र यद्वा दिवि सूर्यस्य प्रभया चन्द्रमसः रेखा हतप्रभा यथा भवति तथा भगवत्या मुखं न भवति। एवं भगवत्याः मुखेन चन्द्रमसः चन्द्रमसः तुलना चन्द्रमसा भगवत् चन्द्रमायाः अत्र तुलना यत्किञ्चित् एव तापि तुलना एव नास्ति इति उत्कृष्टः प्रभावस्तव इति ग्रन्थकर्तुः कंठाशयव्यञ्जिका स्तुतिः। तो इदानीम् अग्रिमे अद्य भट्ट जी नहीं वागत इदानीं शैव शाक्तोपासका श्रद्धालव एव कालीशक्तेरमाह महिमानं ज्ञातुं प्रभवन्ति नान्य इति साधनमर्म जगति शिक्षयितुं कुलाकुलशब्दार्थ प्रत्यापयश्च मातरं स्तौति। कुल इति पदेन किम् अभिप्रेतम् अकुल इति पदेन किम् अभिप्रेतम् कुलाकुल इति पदेन किम् अभिप्रेतम् इति अस्मिन् श्लोके निगृहीतं वर्तते। ये तु कुण्डलशिखा कुलस्थिताः ये भवन्त्यकुलबिन्दुशालिनः ते विदन्ति नु तवाम्ब वैभवम् पूर्णभानमयविश्वगस्मरम्। अत्र कुलस्य रहस्यम् अकुलस्य रहस्यम् कुलाकुलयोः रहस्यम् तत् कथं ज्ञातुं शक्यते। तत्र ये कुण्डलशिखा कुलस्थिताः ये भवन्ति अकुलबिन्दुशालिनः केचन कुण्डलशिखा कुलस्थिताः ये कुण्डलशिखा अर्थात् ये अस्य कश्चित् कुण्डलाकृतिः एकः ऊर्ध्वकुण्डली अधःकुण्डली इत्यादीनां निरूपणावसरे तन्त्रलोके तन्त्रसारे च कुण्डली इति सार्थत्रिवलयाकृति कुण्डली निर्मीयते। तो सा भवति कुण्डलशिखा कुलस्थिता ये तस्मिन् शिखायाः अभ्यन्तरे अर्थात कुण्डलिनी कीदृशी भवति कुण्डलिन्यां षट्त्रिंशत् तत्त्वगृहीता भवति कुण्डलिन्यां षट्त्रिंशत् तत्त्वानि गृहीतानि सन्ति। कुलकुण्डलशिखा कुलस्थिता ये अकुलबिन्दुशालिनश्च भवन्ति ये अकुल कुलोत्तीर्णाः अकुलः बिन्दुः तं तस्य तद्बिन्दुशालिनः बिन्दु इत्यनेन इत्यस्य आराधका यद्वा बिन्दु इत्यस्मिन् अस्य उपासकाः भवन्ति ते विदन्ति नु तवाम्ब वैभवम्। तो कुलकुण्डलशिखा कुलस्थिताः ये साधकाः ते कुण्डलिन्याः कुलकुण्डलिन्याः अभ्यन्तरे स्वात्मानं भावयन्ति। कुलकुण्डली तत्र भवति इडा पिङ्गला सुषुम्ना वज्रिणी चित्रा चित्रा वज्रिणी वज्रिण्याः अभ्यन्तरे भवति कुण्डलिनी कुण्डलिन्याः अभ्यन्तरे भवति षट्त्रिंशत् तत्त्वानि पंचकलाः और सर्वेषां भुवनानां। तो यह साधकः तस्यापि स्थितिः कुलकुण्डलिन्याभ्यन्तरे एव भवति। तो कुलकुण्डलशिखा कुलस्थिताः ये सन्ति हे हे अम्ब तव वैभवं विदन्ति तव वैभवं ज्ञातुं शक्नुवन्ति। अर्थात यावद भगवत्या ऐक्यं न प्राप्यते कुण्डलिन्याः और कुण्डलिनी कुलकुण्डलिनी शिखा रीत्या भगवत्या ऐक्यं न प्राप्यते तावत् भगवत्याः कार्ष्ण्येन भगवत्याः माहात्म्यं ज्ञातुं न शक्यते। ये तत्र शिखायां स्थिताः ये अकुलबिन्दुशालिनाः ये कुलोत्तीर्णाः अर्थात कुलात् उत्तीर्ण अध्वातीतः कुलोत्तीर्णाः यस्य स्थितिर्भवति ते तैरेव अम्ब तव वैभवं सम्यक् ज्ञातुं शक्यते। तो ये कुले स्थिताः कुलान्तर्वर्तिनः कुलैकदेशे परिखण्डाः तेभ्यः
भगवत्याः वैभवं कास्येन अधिगन्तुं न शक्यते। शास्त्रादिभ्यः चक्षुषा तु कथमपि तत् अधिगन्तुं न शक्यते। तत्र भवती भगकुलकुण्डलिन्यां यत्किमपि विश्वं गृहीतं तस्य अनुसन्धानेन तेन ऐक्यं प्राप्त। अतः हठयोगप्रदीपिकायाम् और किम् आसीत् अपरः घेरणसंहितादि इत्यादिषु कुण्डलिनी जागरणावसरे तत्र लिखितं केवलं मूलाधारं मार्गे एव कुण्डलिन्याः जागृता भवन्ति। किन्तु तत्र उक्तं हृदयकमले हृदयकमलात् जीवात्मानम् अधोधचक्रेषु नीत्वा मूलाधारे स्थितया कुण्डलिन्या ऐक्यं विभाव्य ऐक्यं प्रापयित्वा पश्चात् कामकुण्डलिनीं तस्याः कुण्डलिन्याः जागरणेन एकैकं चक्रात् चक्रं दलात् दलं चक्रात् चक्रम् इति ऊर्ध्वं नीत्वा और सहस्रारे परमशिवेन ऐक्यं प्रापयन् इत्येव भवति कुण्डलशिखा कुलस्थिताः कुलकुण्डले कुण्डलिन्यां यावत् स्थिताः तावत् कुण्डलिन्याः अभ्यन्तरे स्थिताः कुण्डलिन्या तादात्म्यापन्नाः सन्तः ते भगवत्याः वैभवं कार्ष्ण्येन वेत्तुं शक्नुवन्ति प्राप्तुं वा शक्नुवन्ति। ये अकुलबिन्दुकुलशालिनः अकुले सहस्रारे तत्र बिन्दुपदमे कुण्डलिनी यदानीं तस्मिन् प्रविलीयते और तत्र कुलकुण्डली तत्र अकुलं शिव इत्याहुः कुलं शक्तिरित्याहुः अकुलं शिव उच्यते। अकुलः अकुलं शिव उच्यते। अकुले शिवे तादात्म्यापन्नाः तेऽपि भगवत्याः वैभवं रूपं वैभवं कार्ष्ण्येन अधिगन्तुं शक्नुवन्ति। परमशिवदृङ्मात्र विषये इति लिखितम् आनन्दलहर्यां भगवती परमशिवस्य एव भगवत्याः सौन्दर्यं वैभवं लावण्यं माधुर्यं भगवत्यां परिच्छिन्नेन एकदेशे परिच्छिन्नेन केनचित् अणुना ज्ञातुं न शक्यते कल्पयितुमपि न शक्यते। इवन शिवेन ऐक्यं प्राप्तः शिवस्य तत्र अविनाभावभूतां परमेश्वर भगवतीं और भगवत्याः वैभवं ते अधिगन्तुं इति आत्मरहस्यम्। ये विदन्ति वैभवं ये शिखा very careful in ऐक्यप्यदानि प्राप्ति कहानिमेव ते शक्तिते जन्मा कलियाः भगवत्याः वैभवम् अधिगन् वेत्तुं गुणगानमजविश्वस्मरम् भवति। यदि प्रपञ्चैकदेशी अवच्छिन्नः जस्य प्रपञ्चम् अधीत्य प्रपञ्चस्य युगपदेव सम्पूर्णं कास्म्यं वैभवं कश्चित् कल्पयेत् चेत् तत्तु कल्पना मात्रम् एव स्यात्। शिवेन शक्तेः विभवः यथा प्रतीयते तथा तु केवलं अकुलबिन्दुशालिनः अकुलबिन्दुं तादात्म्यापन्नः यद्वा कुलकुण्डलशिखा कुलस्थिताः ये साधकाः भक्ताः आराधकाः सन्ति तेभ्यः दिव्याः वैभवं वेत्तुं ज्ञातुम् अधिगन्तुं शक्यते। कीदृशं तद्वैभवं पूर्णभानमय विश्वगस्मरम् अहंता इदन्ता अहंतायाः प्रतियोगी भवति। विश्वं नाम इदन्ता तो इदन्तायाः प्रतियोगित्वेन अहंतायाः पूर्णाहंतायाः स्पारः सम्पूर्णाम् इदंकारास्पदम् आत्मसात् करोति। अतैव उक्तं पूर्णभानमय विश्वघस्मरं तव वैभवम्। यदि किमपि मेयकूटौ प्रविष्टं चैत्यजातं संपर्कः स्यात् चेत् तो तस्य भगवत्याः वैभवः संकोचाय भवति। तद्वैभवः संकोचायते किन्तु ततः उत्तीर्णा भगवत्याः वैभवं पूर्णभानमयं
विश्वं सम्पूर्णं षड्त्रिंशत्तत्त्वात्मकं विश्वं घसमरम् अर्थात आत्मसात् कर्तुं शीलम् अस्त्येति तादृशं भगवत्याः वैभवं केवलं ये कुण्डलिन्याम् आदौ कुण्डलिन्याः ऐक्यं प्राप्ता यथा हठयोग प्रदीपिकादौ और गेरण्ड संहिता सिद्धांत पद्धत्यां हृदय कमलात् जीवम् अवतार्य मूलाधारे कुण्डलिन्याः इदानीम् ऐक्यं प्राप्नुवन्ति तस्य नाम भवति कुण्डलशिखा कुलस्थिता कुण्डलशिखायां कुण्डल इति कुण्डलिनी इत्यस्यैव तत्र कुण्डल इति नाम वर्तते और यदानीं सा कुण्डलिनी उक्तं गेरण्ड तत्र हठयोग प्रदीपिकायाः टीकायां कफवात पित्तादिभिः पीता ब्रह्मनाड्याः मुखं स्वमुखेन पिदधति सा कुण्डलिनी प्रसुप्ताकारा भवति तेन जीवम् ऐक्यं विधाय जीवेन तस्य तादात्म्यं विधाय सा भस्त्रिकादिभिः प्राणायामादिभिः शक्तिसञ्चालिनी इत्यादि मुद्राभिः गुरुपदिष्टोपायेन गुरुपदिष्टोपायाः नादश्रवणादिभिः सा कुण्डलिनी यदानीं तस्यां कुण्डलिन्यां जीवभावेन तादात्म्यापन्नाः भगवत्या वैभवं विन्दति तादात्म्यत्वात् तेन तादात्म्यापन्नः भगवत्याः वैभवं कार्ष्ण्येन अनुभवितुं शक्नोति और ये च कुण्डलिन्याः तत्र प्रोक्तं किं दण्डाहत इव उरगी कुण्डली दण्डाहत इव उरगी तस्याः उत्थानं भवति और तदनन्तरं दलाद्दलं चक्राच्चक्रम् उपरि गत्वा सहस्रारेण ऐक्यं प्राप्ते भवन्ति अकुलबिन्दुशालिनः तेभ्यः वा पूर्णभानमय विश्वघस्मरं तव एयम्ब तव वैभवं वेत्तुम् अधिगन्तुं शक्यते। अद्य बॉबीजी नागतः। कुत्रापि व्यापृतः भवेदाचार्य। हाँ व्यापृतः भविष्यति इदानीं देहल्यामेव वर्तते यद्वा लुधियाना वर्तते। तो शक्ति मर्मम ये केवलं शक्ति अंतर्भूता केवलं प्रपंचैक देशे परिमिता शास्त्रादित्य शास्त्र पुस्तक निरीक्षणादि भगवत्या वैभवम् उक्तं सौंदर्य लहर्यां तदीयं सौंदर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राकल्पं ते कथमपि विरञ्चे प्रवृतयः यदा लोकौत्सुक्यादमरगणा यान्ति मनसा तपोभिर्दुष्पापमपि गिरिशसा युज्य पदवीम् लौकोत सुख्यात लौकोत सुख्यात अपि लोकोत सुख्यात अमरललना मनसा सायुज्य पदवीं प्राप्नुवन्ति तत् कथं प्राप्नुवन्ति अमरलौकोत सुख्यात भगवत्याः मनसा एव त्वदीयं सौन्दर्यं त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राकल्पं ते कथमपि विरञ्चि प्रवर्तय विरञ्चि अपि कविरेव तो विरञ्चि प्रभृतयः कवयः कथमपि कल्पयन्ति तत्र लक्षणा व्यञ्जना उपमा अलङ्कार इत्यादीनां गतिरेव न किं भवति उपमितो उपमेयः गगनं गगनाकारं सागरसागरोपमा एवं भगवत्याः सौन्दर्यं लावण्यं तत्तु तादृशम् एव भवति वैभवं भगवत्यानुरूपं तस्य कश्चित् तुलना तु न भवति अस्य उद्देश्यस्य उपमा एव नास्ति तो तादृशं भगवत्या वैभवं भवति तो तत् केनापि कल्पयितुं न शक्यते कथमपि विरञ्चि प्रवृत्तये यदा लोकोतु सुख्यादमरलना अमरललनाः अमरललना अर्थात ये अमरललना अमरा एव ललना अस्य कथा एवं वर्तते यदानीं बण्डासुरेण भीताः त्रस्ताः सर्वेपि देवता शिरदिनौः स्वात्मानम् आत्मानम् उतवन्तः तो तदनन्तरं भगवत्याः संकल्पेन ता एव देवता अणिमादिसिद्धिरूपेण परिणताः ततः अमरललनाकाराः अर्थात् स्त्रीवेषधारिणः तस्मात् चिदग्निकुण्डात् विनिर्गताः तथैव अमरललना इत्यस्य व्याख्यानं कैशिककर्णपरम्परया एव व्याख्यानम् अस्य श्रूयते अमरललना यान्ति अमरललना अमरा एव ललना यद्वा अमराणां ललना इन्द्रादीनां शची
और स्वाहा इंद्रस्य संयमनी, यमस्य संयमनी, निरति वरुणस्य वारुणी, और अस्य प्राणशक्ति भवति वायोः। एवं येषाम् अमराणां देवानां दिग्देवतानां याः शक्तयः सन्ति, तेऽपि मनसा देव्याः कीदृशं रूपं भवति, यतोहि तत्र वचोभिः तु वचसां तत्र वाचां गतिरेव न, मनसापि कल्पयितुं शक्यते। तो यदि ब्रह्मा प्रभृतयः कवयः सर्वज्ञकल्पाः ब्रह्माणः तेऽपि कथमपि कल्पयन्ति, तो अमरललनानां तु का वार्ता। तो तेऽपि अमरललना भगवत्याः स्वरूपं कल्पयन् ते सदाशिवभावं प्राप्नुवन्ति। यतो हि भगवत्याः रूपं कीदृशं वैभवं, पूर्णभानमय विश्वघस्मरं केवलं शिवेनैव एवं विधं रूपम् अधिगन्तुं शक्यते। ये स्वयं विश्वस्य कस्मिंश्चित् देशविशेषे परिचिन्नेन विश्वघस्मरं रूपं कथं ज्ञातुं शक्यते। कश्चित् एवं ब्रूयात्, भोवि भट्टजी आगतः? आगतः। आदि यदि कश्चित् एवं ब्रूयात्, मम पुरतः ऐटं बम् इति नामधेयः स्फोटयतु, पश्यामस्तावत् तस्य कीदृशी ध्वनिः भवति। तत् शक्यते किम्? न शक्यते। यत्र ऐटं बम् इति नामधेयः यस्य स्फोटः भवति, स तु ये केचन द्रष्टारः श्रोतारः ते सर्वे तत्रैव नङ्क्ष्यन्ति। कथमपि विरिञ्च्य प्रभृतयः तेऽपि प्रलयशेषिणं, प्रलयात्यये किम् अवशिष्यते, तो तत् कथं ज्ञातुं शक्यन्ते। यत्किमपि प्रविलीयते तस्मिन् अन्तर्भूताः खलु ते। कथमपि कथं महता कष्टेन तेभ्यः कल्पयितुं शक्यते भगवत्याः सौन्दर्यं। यतो हि सौन्दर्यलहर्यां भगवत्याः सौन्दर्यस्य निरूपणं मुख्यं वर्तते। और अत्र अस्मिन् चिदगगनचन्द्रिकायां भगवत्याः तात्विकम् आध्यात्मिकम् अर्थात् आगमोक्तं रहस्यं मुख्यं वर्तते। तो आगमोक्तं रहस्यं भगवत्याः किं वर्तते? पूर्णभानमया पूर्णाहंतात्मकं यत् भगवत्याः स्वसंविदाकारतया चैत्यकलङ्कवर्ज्याया स्थिति शुद्ध संविदाकारतया अवस्थितिः आनन्दः विश्रान्तिः तस्य नाम भवति वैभवः। तो तादृशं वैभवम् और कीदृशं विश्वघस्मरम् इदङ्कारास्पदम् इदन्तायाः प्रतियोगित्वेन यत्किमपि इदन्तायाम् अन्तर्वर्ति तत्सर्वम् आत्मसात् करोति। तादृशं वैभवम् ये कुण्डली शिखाकुले स्थिताः, अर्थात् ये हृदय अनाहत चक्रात् जीवात्मानम् अधोदः लीत्वा, अर्थात् अनाहत मणिपुर स्वाधिष्ठान मूलाधारे तत्र प्रसुप्तया कुण्डलिन्याः ऐक्यं भावयित्वा, तेन ऐक्यं गत्वा कुण्डलिनीं स्वसङ्कल्पादिबलेन गुरुणा उपदिष्ट मार्गेण ये उत्थापयन्ति, एतावता कुण्डलशिखाकुलस्थितानां व्यापारः। ये कुण्डलिनीम् उत्थाप्य उन्नयन्ति दलाद्दलं चक्रात् चक्रं सहस्रारपर्यन्तं नीत्वा तत्र सहस्रारे अकुलबिन्दु इत्यत्र ये अवस्थिताः जायन्ते, तेभ्यः एवं विधं पारमार्थिकं रूपम् अधिगन्तुं शक्यते, अन्येन केनचित् नहि। तो मानसाज्ञाननाशाय केवलं शक्तिरेव प्रभुरिति विद्वद्गणभवसाक्षिकं तथ्यम् उद्घाटयन् सर्वस्मिन् शाक्तौ पैकभावनां दृढयितुं मातरं संस्तौति। इदानीं मानस अज्ञाननाशनाय तत्र भगवत्याः स्वरूपस्य आविष्कारे प्रतिबन्धः मानसम् अज्ञानं भवति। तद् अज्ञानस्य अपाकरणम् अपि तेन भगवत्या एव क्रियते। कथं क्रियते? ये कूपनिखानकन्यायेन, न्यायः जानाति भट्टजी? नहीं। कूपं कश्चित् खनिकः निखानकः कूपं खनोति। कूपं कूपं निखनन्
ततः धूलिना स तु पांशुलगात्रः जायते, धूलिधूसरितः भवति। तो निखन्य निखन्य यदानीं कूपात् जलस्य धारा उपरि प्रवहति, धारा निर्गच्छति, तो तया एव धारया स तु शुद्धः अपि भवति, तेन स तु तस्य धूल्यादीनि अपाक्रियन्ते। अस्य नाम भवति कूपनिखानकन्यायः। कूपनिखानकन्यायेन भगवत्याः महात्म्यावगतौ मानस अज्ञानादिकं ये केचन प्रतिबन्धाः सन्ति, येषां निराकरणाय भगवती एव आराध्यते। भगवतीम् आराधयन् भगवत्याः आराधना प्रत्यूहानि अपि अपगच्छन्ति और भगवत्या आत्मसात् क्रियते। भगवत आत्मसात् कारणम् एव भवति कुलकुण्डलिनी शिखायां कुण्डलशिखा कुले स्थितिः भवति यदानीं भगवत्या आत्मसात् क्रियते। और यदानीं भगवती शिवेन तादात्म्यापन्ना स्वयं शिव अकुल सहस्रारे न यदानीं शिवः सहस्रारे बिंदुना ऐक्यं बिंदुरूप शिवेन चंद्रबिंबरूप शिवेन ऐक्यं प्राप्नोति, तदानीं शिवेन तादात्म्यापन्नः स तु साधकः भगवत्याः वास्तविकं भगवत्याः यथा भगवत्याः रूपं वैभवम् अधिगन्तुं शक्नोति। इदानीम् उच्यते ज्योतिषाम्बशिखया पहन्यते, ज्योतिषाम्बशिखया निपहन्यते, पुंसि चैतसिकमुद्धतं तमः, पुंसि चैतसिकमुद्धतं तमः, यत् पथ प्रधनलक्ष्मपुङ्खितं, यत्पथप्रथनलक्ष्यमपुङ्खितं, यत् प्रधनलक्ष्मपुङ्खितं, यत्पथप्रथनलक्ष्मपुङ्खितं, तत्त्वमेव शिवशक्तिरप्यसि। तत्त्वमेव शिवशक्तिरप्यसि। उत्तम साधकानां विषये ये कुंडलिनी जागरणादौ शाक्तोपाये निष्णाताः साधकाः कुंडलिन्याः अंतर्वर्तिनम् अपि भगवतीं कुंडलिन्याम् कुंडलिन्याः अंतर्वर्तिनं विश्वाकृतिं भगवतीम् अधिगन्तुं शक्नुवन्ति, भगवत्या विभवं विन्दन्ति। और कुंडलिनी यदानीं शिवेन ऐक्यं प्राप्नोति तदानीं तेव शिवम् ऐक्यम् अर्थात् पूर्णाहन्तायाः स्पारं प्राप्य ते इदंकारास्पदत्वं विश्वं अधिगन्तुं भगवत्याः वैभवम् अधिगन्तुं शक्नुवन्ति। किन्तु ये किञ्चित् प्रतिबद्धाः सन्ति तेषां ज्योतिरूपस्य भगवत्याः स्वयं चैतसिकम् उद्धतं तमः चित्त अंतःकरण अंतर्गतं यत् तमः वर्तते, तमः भवति चित्त अंतर्भूतं तमः। आगमशास्त्र रीत्या मनबुद्धि अहंकार इत्यादिषु अहंकारः भवति तमः, बुद्धिर्भवति सत्वं, मनः भवति रजः, अहंकारः भवति तमः। तो चैतसिकम् उद्धतं तमः यत् कुंडलिनी जागरणादिभिः कुंडलिनी तादात्म्यापन्नेन जीवेन यद् भगवत्याः स्वरूपं येन विधीयते आच्छाद्यते सम्यगधिगन्तुं येन न दीयते तादृशं तमः कथं हट्यते तव ज्योतिषाम्बशिखया पहन्यते। पुंसां चैतन्य अंतर्गतं तमः, तत्र तमः नाम अत्र जडत्वं जाड्यम् अपि तम इत्यस्य पर्यायः भवति, तत्सर्वम् अपहन्यते। स्वयमेव ज्योतिरूपायाः भगवत्याः शिखया पुंसि चैतसिकम् उद्धतं तमः अपहन्यते। यथा कस्मिंश्चित् गुहायां दीर्घकाल अनन्तकालात् सृष्टिकालमारभ्य अन्धकारः वर्तते, तत्र सकृदपि यदि कश्चित् दीपं प्रज्वालयेत् चेत् तत्क्षणात् तत् गुहायाः अन्तर्वर्ति तमः तत्क्षणादेव नश्यति। एवं अनादिमत् चैतसिकम् उद्धतं तमः यदानीं भगवती ज्योतिरूपस्य ज्योतिरूपिण्याः भगवत्याः यदानीम् आविर्भावः आविष्कारः भवति तदानीं तस्याः ज्योतेः शिखया तमः
हन्यते। उद्धतं तमः, उद्धतं नाम ये तमसा तत्र शून्य प्रमाद मायाधस्तनेषु शून्य प्रमाद प्रमात्रकूटौ किमपि तत्र यथावत् किमपि अधिगन्तुं न शक्यते। अतएव उद्धतं तमः अयथावत् प्रजानाति। यत् प्रथनलक्ष्मपुङ्कितं यस्य चैतसिक उद्धतस्य तमसः प्रथन रूपलक्ष्मणा लक्षणेन पुङ्खितं तेन प्रथनस्य प्रथनपथस्य प्रथनम् अर्थात् पथम् आलोकयति। पथस्य प्रथनम् एव पंथानः आलोकनम्। तो लक्ष्मपुङ्खितं यथा तस्य पंथानः तस्य पिच्छलं तत्र भवति, तस्य देशभाषायां मशाल् इति नामधेयः। तो तादृशे पथ तत्र कुण्डलिन्याः यद्वा चेतसः पंथानम् आलोकयितुं तस्य लक्ष्मणे तस्य पुङ्खितम् अर्थात् तस्य युक्तं तैलादि युक्तं यत् ये मशाल इत्यादिकं भवति तेन तत्त्वमेव शिवशक्तिरप्यसि। यया ज्योतिषा मनुष्याणां हृदयान्तर्गतं तमः हन्यते और तेषां तत्र यथा गहने तमसि कश्चित् यदि ततः परम्पारं गन्तुम् इच्छेत और ये हस्ते बनैषि मशाल इति नामधेयः दीपम् आदाय चलति, तो तस्य प्रथनलक्ष्मणेन तस्य तमसः प्रथनेन लक्षणेन पुंसितं यत् तत्त्वम् अर्थात् यत् ज्योतिस्वरूपम् अर्थात् अत्र तु तत्र उद्धतं तमः अपसारितुम् और तस्य पंथानं मार्गस्य प्रथनाय यल्लक्ष्मपुङ्कितं यत् आलोकः वर्तते तत्त्वमेव अर्थात् तत्र साध्यमपि भवति साधनमपि भवति एव और अन्य साध्य साधनातीतं यत् स्वप्रकाशात्मतया अवस्थितिः तच्च भवत्याः एव रूपम् इति अस्य श्लोकस्य निगूढोऽभिप्रायः। एवं कुलमार्गसारसर्वस्वे पुंसि जीवेयणौ यच्चैतसिकं मानसं महारथम् उद्धतमनारितमो ज्ञानान्धकारो विद्यते तत्तव ज्योतिः। अभिन्न शिखया ज्वालया मरीच्या वा अवहन्यते अवस्त्रियते विनाश्यते। यत्तत्पदेन पूर्वोक्त कुण्डलिस्यैव शिवशक्ति ग्राह्ये अत्र तत्त्वमेव तत् अपसारितुं तस्य निबिड़े अंधकारे गंतुम यत् ये ज्वाला इत्यादिकं मशाल इत्यादिकम् आदाय जनाः गच्छन्ति, तो तत् तस्य निबिडस्य निवारणाय अंधकारस्य निवारणाय और यत्र प्राप्तव्यस्य प्राप्त्यर्थम् अपि यत् तत्त्वं तत् हे भगवती त्वमेव वर्तते, त्वमेव साध्यं त्वमेव साधनम् और त्वमेव प्राप्य साधनमिनिर्मुक्ता। तो बोलो क्यों वर्ज्य जी स्वामी जी। यत्पदेन पूर्वोक्तं कुलाकुलाख्ये शिवशक्तौ ग्राह्ये। तत्र कुलं शिव इत्याहुः अकुलं शिव इत्याहुः कुलं शक्तिः प्रकीर्तिता। यस्ति यस्या वा पंथा तत्पथः तस्य प्रथन स्थापनं पुनर्विधानेन जनेषु स्थानं तमेव लक्ष्मणं किं प्रधानं लक्ष्म चिह्न प्रधानयो इत्यनेन पुंखितं युक्तं तत्त्वम्। शिवाभिन्न शक्ति तत्त्वमेव तस्यापि त्वमेव अर्थात कुलमार्ग ख्यापन लक्षण योगेन शक्ति तत्त्वेन कालक्रमेण उपक्षिता। अत्र उक्तं कविभिः भक्तिभ्यः किं तन्न यन्न भवसि देवि शशाङ्कमौले ऐश्वर्यमायतनमावरणानि च त्वं किं तत्न यन्न भवति देवि शशाङ्कमौलेः। अर्थात शशाङ्कमौलेः सर्वस्वं भवति एव। शशाङ्कमौलेः शिवस्य शिवत्वम् अपि भवत्या एव प्रत्यभिज्ञायते। अतएव भवति एव तत्र शिवा विनाभावभूता शिवस्य प्रापिका शिवस्वरूपा शिव अविनाभावभूताः और शिवात् कृतज्ञ ज्ञानेच्छा क्रिया चित्पराम्बिका रौद्री
और ज्येष्ठा इत्यादि रूपेण प्रविभक्ता एका भवति भगवती एव भवति इत्यस्य उपाय उपेय और साधकः त्रयाणां त्रितयान् भगवती स्व सिदात्मकतया ज्ञापयति। तो अग्रिमे इदानीं सूर्यप्रकाशेन प्रकाशित चन्द्रशतस्य ज्योत्स्नाभिर्यावत् शीतलत्वाह्लादकत्वादि प्राप्यते ततोप्यधिकं तव भात्मकशरीरेण प्राप्यत इति तथ्यं शक्तिप्रशंसामुखेन वर्णयन् प्रापणार्थम् अभ्यर्थयन् मातरं विशिनष्टि। इदानीं सूर्यमुखेन सूर्यप्रकाशेन सूर्यः स्वप्रकाशात्मा शिवः तस्य प्रकाशेन ललितासहस्रनामसु वर्तते कामेश्वर मुखालोक कल्पित श्री गणेश्वर भगवती कामेश्वरस्य भगवतः मुखालोकम् आदाय गणेशं कल्पयति। ये ब्रह्मांड पुराणे अस्य ललितोपाख्याने अस्य बहु तत्र विस्तरः वर्तते। अन्यत्र तु क्वचित् देव्याः तो उद्वर्तनेनैव किं गणेशः निर्मीयते। क्वचित् गणेशः भवति आद्यः गणेशः भवति। गणेशे सति एव ब्रह्मा विष्णु रुद्र इत्यादीनां स्वस्वकर्मे निष्मृत्युः प्रवृत्तिः दृश्यते। किन्तु अत्र प्रापण मातरं स्तौति तत्सर्वं भगवता भाष्यकारेण केन कठोपनिषद भाष्ये उक्तं तस्मात् आत्मलाभाय आत्मप्रार्थना एव आत्मप्राप्त्युपायः। शर्ममावागा एवमाचार्य आत्म आत्मप्राप्त्यर्थम आत्मलाभाय आत्मप्राप्त्यर्थम आत्मप्राप्त्यर्थम आत्मप्रार्थना एव उपायः। सत्यम् आचार्य सत्यम्। एवं अत्र शक्ति प्रशंसार्थम् उक्तं निहिनुदोदितशतार्कदीधितिः निन्नतोदितशतार्कदीदिति अन्नचन्द्रशतलक्ष्मचन्द्रिकम् छन्नचन्द्रशतलक्ष्मचन्द्रिकम् त्वं बिभर्षि वपुरं बभात्मकम् तं बिभर्षिवपुरं बभात्मकम् तत्प्रवेश्य कुरु मामनामयम्। तत्प्रवेश्य कुरु मामनामयम्। माम अनामयम् अनामयः अत्रस्य पदसंगति एवं भविष्यति ये हे भगवती यत् भात्मकम् अम्ब भात्म यत् हे अम्ब यत् भात्मकं यद् वपुः त्वं बिभर्षि तत् प्रवेश्य तं प्रकाशात्मकं भात्मकं शरीरं प्रविश्य माम अनामयं कुरु। अनामयः तत्र भवति आमयः व्याधयः अनामयः संसार व्याधेः एव चिकित्सा भवति। चिकित्सार्थं महाकविः प्रार्थयति माम अनामयं कुरु। निहिनुदोदितशतार्कदीधितिः शतार्कदीधितिः चंद्र सूर्यकोटि सहस्राभः चंद्रकोटि सुशीतलम्। भगवत्या रूपं कुंडलिन्याः प्रातः स्मरणादो लिखितं चंद्रभंगि निहिनुदोदितशतार्कदीधितिः सूर्यकोटि समप्रभः। एक सहस्र सूर्यकोटि प्रभा वर्तते किंतु तादृशं किम ऊष्मा नास्ति तादृशं घर्म नास्ति। तो एवं ज्वाज्वल्यमानम् अपि भगवत्याः विग्रहं चन्द्रशत लक्ष्मचन्द्रिकं तस्य चन्द्रिका छटा रश्मयः एक शतचन्द्रसदृशाः शीतलाः और केवलम् एकः यद्यपि भासमानं दीप्तिः तस्य सहस्र अर्थात शत सूर्य सदृशं तस्य दीदितिः वर्तते और किंतु शीतलता भवति केवलम् एक शत चंद्राणां
चंद्रिका सदृशं शीतलं भवति। तो तादृशं भगवत्याः भामकं प्रकाशात्मकं यत् रूपं भवति तत् प्रविश्य कुरु मामनामयम्। अस्मिन् मां प्रविश्य तादृशं भावकं भारूपं प्रविश्य मामनामयं निरोगं कुरु मम भवरोगं नाशय। सौंदर्यलहर्यां भगवान भाष्यकारः आद्य शंकराचार्य जी लिखति किरंती मंगेभ्या किरण निकुरंबामृतरसम किरंती मंगेभ्या किरण निकुरंबामृतरसम हिमकर्शिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरपृष्ठां दृष्ट्या सुखयति सुधाधारशिरय। या भगवत्या एवं विधम रूपं स्वहृदये ध्यायति स यथा शकुन्तः अर्थात गरुड़ः सर्पाणां विषं शमयति एवं स स्तमेषां व्याधीनां प्रशमने समर्थः जायते आरोग्यं च प्रवर्तते। अत्र रोगार्थस्य रोगनिवृत्तौ स्वस्थता। रोग यथा स्वास्थ्यं भवति रोगस्य निवृत्तिः। तो यावद् भवरोगः तावत् स्वयं रुग्णः स्वयं आत्मनः चिकित्सां कर्तुं न शक्नोति। अत एव भगवतीं प्रार्थयति माम् अनामयं कुरु। तो अत्र मन्दमध्यानां ये सांख्यशास्त्रं न जानन्ति सा चेदपार्था इति किं भवति त्रिविध जिघासा तापत्रयाभिघाता जिघासा एवं तापत्रयाभिघाता इत्यासा तदभिघातके हेतौ दृष्टे सा पार्था चेन्न एकान्तात्यन्ततो भावात्। तत्र एकान्ततः कस्यापि अनामयं तत् भवितुं न शक्नोति। एकः व्याधि आगता सा चिकित्सा अपरा समुत्पन्ना सापि चिकित्सा उच्यते शरीरं व्याधिमन्दिरम्। तो एवम् आहत्य विदुषा विद्वांसः सम्पूर्णं भवजातम् एव रोग इति बुद्ध्याः भावयन्ति। तादृशं मम भवरोगं विनाश्रय माम् अन्नामयं कुरु स्वस्थं कुरु। ईदृशेन सूर्य समतुल्य भारूपेण और चंद्रमा सदृशेन शीतलेन। तो अत्र यद्यपि उभयोः युगपत्तवस्थितिः आगमशास्त्रेऽपि न सत्क्रियते। अत एव उपरि प्रोक्तं व्याख्यात्रिणा यत् सूर्यप्रकाशेन प्रकाशितचन्द्रस्य स्वतः प्रकाशात् चन्द्रमसः न भवति, चन्द्रमा न भवति। अत एव सूर्यस्य प्रकाशम् आदाय और आत्मनः शैत्यम् आदाय उभयोः संयोगेन यत् भगवत्याः अमृतात्मकं रूपम् अस्य नाम अपि अमृतेश्वरी इति नाम भवति। किरन्ती मंगेभ्यः किरणनिकुरम्बामृतरसं हृदि त्वां ध्यायेद्यः हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरपृष्ठं दृष्ट्या सुखयति सुधाधारशिरः। अस्य अनुष्ठानेन शक्तिपात सामर्थ्यम् अपि जन्यते। शक्तिसञ्चारस्य ये सुधाधारशिरा एका नाड़ी भवति अमृतनाड़ी। सा अमृतनाड़ी कस्यचित् मते दक्ष अस्य अंगुष्ठाग्रिदस्य अनामिकायाः अग्रभागे भवति, तेषाञ्चित् अमृतनाड़ी चक्षुषी भवति। तत्र मतान्तराणि सन्ति, किन्तु येन दृष्टिमात्रेणैव स रोगान् शमयितुं समर्थः जायते। ये लौकिकानां रोगाणां प्रशमने सामर्थ्यं तु यत्किञ्चिदेव तत् भवरोगम् अपि प्रशमयितुं समर्थः भवति। तो हे अम्ब अत्र महाकविना प्रार्थ्यते त्वं बिभर्षि वपुरं मभात्मकं प्रकाशात्मकं यत् त्वया रूपं यत् रूपम् आसाद्यते तं रूपं प्रविश्य तेन रूपेण मां मम अन्तःकरणे मम हृदये प्रविश्य माम् अनामयं कुरु। कपवात पित्तादि और एते धातुवादि वैषम्यजन्यं यत् आधय व्याधय सन्ति तान् अपाकुरु। भुवनम जी भट्ट जी। जी स्वामी चरणा।
तो सातिशय शैत्याह्लादकत्वमुच्यते न धामनि तत्र अतिशय ह्लादकत्वं भवति शैत्यस्य यस्यैव नाम शिशिर उपचार इति नामधेयः भवति ये भावयन्त्यमृतबाहिभिरंशुजालैराप्यायमान भुवनामृतेश्वरीं तां ते लङ्घयन्ति ननु मातरलङ्घनीयाम् ब्रह्मादिविस्तुरवरैरपि कालकक्षाम् कालकक्षा भवति रोगादिव्याधिरोग इत्यादिभिः आयुः ह्रसति आत्मनः अमृतत्व नित्य मुक्त अमृतत्व अमृतत्वरूपात् प्रत्यवः भवति धर्माभिः मरणधर्मेभ्यः देह स्थूल सूक्ष्म कारण इत्यादि संघातेन तादात्म्यं भवति किन्तु सातिशय शैत्याह्लादकत्वं शैत्ये सति आह्लादकत्वं भवति चन्द्रमाया यथा आह्लादकं तत् किं भवति कौमुदी कौमुदी को तां मोदयति आह्लादयति इति कुमुदश्चन्द्र एवं वायुभट्टं लघु सिद्धांत कौमुदी कंठस्थं कृतम् लघु सिद्धांत कौमुदी कौ पृथिव्यां मोदयति कुमुदश्चन्द्रः एवं स्वाभेदेन संस्थापय इति अत्र स्वाभेदेन संस्थापयः नाम यदानीं भेदाग्रहपूर्वकं तु व्याधीनां प्रशमनं न भवति द्वैतमूलं महोदुःखं नान्यत् तस्यास्ति भेषजम् अभेदं विना कस्यापि द्वैतमूलजन्य आधीनां व्याधीनां प्रशमनं द्वैतेन अद्वैतेनैव भवति अतैव मां स्वाभेदेन संस्थापय एक अस्यापि प्रार्थना स्वाभेदे क्रियते अहमित्येव विभावये भवानी अहमित्येव विभावये भवानी इत्यस्य अपि तात्पर्यं स्वात्मा भेदेन अवस्थितिरेव वर्तते इदानीं काल्याः उपासकः शक्तिचरणसंश्रयं कामयमानो मुनिभिरुपास्यां तां स्तुतिभिः संयोजयन् शरणागतिं प्रकटयति शक्तिचरण संशयं कामयमानः शक्त्याः चरणं शक्तिचरणं भवति शक्तिचरण तत्र लौकिके पक्षे तु चरणम् एव भवति करणचरणैः षट्चरणताम् करणचरणैः षट्चरणताम् तव चरणकमले मम चित्तं ये षट्चरणं मम ये मनोबुद्धि ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि और मनोबुद्धि चित्त अहंकारः षड्चरणतां भ्रमराकृतिर्भूत्वा भवत्या चरणयोः प्रविलात् तस्य विलीनं स्यात् इदानीम् उपासकः शक्तिचरणसंशयं भगवत्याः चरणस्य संशयेन कामयमानो संशयं कामयमानो मुनिभिरुपास्यां तां स्तुतिभिः संयोजयन् शरणागतिं प्रार्थयति प्रपद्येथा चेतः सकल जननीमेव शरणं त्वं कुलाख्यशसि भानुपावके त्वं कुलाख्यशसि भानुपावके भ्राजमानकरणात्मनायिके भ्राजमानकरणात्मनायिके संस्मृतासि मुनिचित्तमण्डपे संस्मृतासि मुनिचित्तमण्डपे अद्य मे कुरुतवाङ्घ्रिसंशयम् अद्य मे पुरुतवाङ्घ्रिसंश्रयम् हे भगवती त्वं कीदृशी कुलाख्य शशिभानुपावके कुण्डलिन्यां भवति भानु अग्निकुंडलिनी सूर्य कुंडलिनी और चंद्र कुंडलिनी तो सूर्य कुंडलिनी मूलाधारम आरभ्य मणिपुर पर्यंतं भवति सूर्य कुंडलिनी मणिपुरम आरभ्य आज्ञा पर्यंतं भवति आज्ञामारभ्य सहस्रार पर्यंतं भवति चंद्र कुंडलिनी
विराजमानकरणात्मनायिके एवं रूपा एवं विधाः त्वं करणानाम् आत्मनायिके इन्द्रियाणाम् आत्मत्वेन विराजमान इन्द्रियाणाम् अधिष्ठात्री भूतानां चातुलेषु या भूतेषु सततं तस्यै व्याप्ये देव्यै नमो नमः। तो एवं विराजमान करणात्मनायिके त्वम अग्नि सूर्य और चंद्र कुंडलिनी रूपेण विराजमाना संस्मृता मुनि चित्त मंडपे। तो एवं कुंडलिनी रूपेण भवत्याः स्मरणं कैः क्रियते? मुनिभ्यः क्रियते। देवी भागवते अष्टोत्तर शत शक्तिपीठेषु योगीनां मूलाधारे भगवती कुंडलिनी रूपेण निवसति एवं लिखित। तो मुनिभ्यः स्वचित्त मंडपे एवं विधां कुलकुंडलिनी अर्थात कुंडलिनी रूपां भवती रूपां देवी रूपा भगवती ध्यायते। संस्मृतासि अद्य मे कुरु तवाङ्घ्रि संशयम् एवं महाकवि स्तौति अद्य मे तव अंघ्रि संशयम् माम तव चरणे मम चित्तम तव चरणे प्रविलापयो। ददानि दीनेभ्यः श्रियमनिशमाशानुसदृशीम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम्। ये तत्र तव चरणे मम करणचरणम् अर्थात षट्चरणः द्विरेफः भ्रमरः षट्चरणवान् भवति। तो षट्चरणः द्विरेफः भवत्याः चरण नलिने चरणकमले कमलं समाश्रयतु इति रूपं मम उपरि अनुग्रहं कुरु। ददाने दीनेभ्यः श्रियमनिशमासानुदश अमन्दं सौन्दर्यं प्रकरमकरन्दं विकिरिते तवास्मिन् मन्दारे स्तवकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैः षड्चरणतां। भगवान् शंकराचार्यः भगवतीं पराम्बां स्तौति। ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्यं प्रकरमकरन्दं विकिरिते। भगवत्या चरणकमलं कीदृशम्? अमन्दं सौन्दर्यं चरण मकरन्दं विकिरिते तवास्मिन् मन्दारस्तवक सुभगे यातु चरणे। ये मंदार सुभगे तदीये चरणे यादु चरणे अमन्दं सौन्दर्यं त्वदीय यादु चरणे मम करणचरणैः षट्चरणतां। करणचरणैः अर्थात मनोबुद्धि चित्त अहंकार इति चत्वारि ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि अष्ट। तो करणचरणैः षट्चरणतां। षट्चरणः द्विरेफः यथा भ्रमरः कमलं समाश्रयति एवं मम पुरी सूक्ष्म पुर्यष्टकं तव चरण नलिन युगमं समाश्रयतु इति भगवतः शंकराचार्यवर्याणां प्रार्थना। और अत्र महाकविना एवं क्रियते। संस्मृतासि मुनिचित्तमण्डपे मुनयः आद्य शंकराचार्यवर्याः मुनयः यतया अपि एकः गौरी दशकं नाम स्तोत्रं वर्तते। तस्य ये शंकराचार्याणां कृतिः गौरी दशकम्। अत्र उक्ते लोकातीतैः हृदिमृग्यां लोकातीतैः मुनिभिः हृदिमृग्यां। लोकातीताः यैः लोकानां वेदानां और ऐषणानां परित्यागं कृतं तेषां हृदये तेभ्यः वा स्वहृदये अन्विष्यते या ता यद्वा तेषां हृदये विराजमानाः अन्येभ्यः योगिनां महात्मनां शुश्रूषादिभिः या अन्विष्यते या प्रार्थ्यते ता। एवं द्विविधोऽपि अस्य अर्थः समीचीनम्। लोकातीतैः योगीः वृन्दैः हृदिगम्यां हृदिमृग्याम् एवं संस्मृतासि मुनीनां चित्तमण्डपे विराजमानायाः भगवत्याः एवं विधा
कुंडलिनी त्रय रूपेण अग्निकुंडलिनी सूर्यकुंडलिनी चंद्रकुंडलिनी रूपेण या यत् स्मरणं भवति यद्वा कूटत्रय रूपेण यदि मूर्धरूपं योगिनां हृदये विराजमान तर्हि वाग्वकूटैक स्वरूप मुखपुंगजा कंठादकरिपर्यंत मध्यकूट स्वरूपिणी शक्तिकूटैक तापन्न कट्टदो भागधारिणी कूटत्रय कलेवर तो अग्नि चंद्र सूर्य और चंद्रमा कूटत्रय कलेवरा कूट तेषां त्रिकूट त्रिकूटात्मिकाया भगवती मुनीनां चित्तमंडपे मुनिभिः स्मर्यते सा ता अद्य मे कुरु तवांघ्रि संशयम् इत्थं बहुधा भगवती माम मम मम माम स्वचरणे चरणे प्रविलापयतु या मम समाश्रयं तस्याः चरणे भवति अस्य भगवत्याः शरणागतिं प्रकटयतु हे अम्ब चराचररूपे अत्र पद्मे कुलपद्मेन शशिभानुपावकाग्रहीता कुलाख्यानां शशिभानुपावका समूह सत्संबोधनं मुक्तरू राजमानासि स्वप्रतिनियतकार्यनिष्पादनदक्षापि करणानि त्रयोदशकरणानि आत्मा च तेषां नायिका नेत्री नियामिका तत्सम्बोधने हे देवी मुनीनां शाक्तशैव दर्शनावगन्त्रीणां चित्तांसि अत्र मुनयः इति पदेन ऋषयः मुनयः साधुवः नानामतं महर्षीणां मुनीना मुनीनां साधूनां तथा एवं योगया मुनयः भवन्ति पतञ्जलादय ऋषयः भवन्ति व्यासादय साधवः भवन्ति ये साधवः भवन्ति कणाद प्रभृतयः तो येषां कृते मुनीनां मननशीलानां हृदये यत् शाक्तशैव दर्शन अवगन्त्रीणां चित्तांसि दर्शनस्य महात्म्यं श्रीचक्रे यथा षड्दर्शनानां पूजा भवति क्वचित् तु दर्शनानि एव सर्वेषु आवरणेषु दर्शनानि एव भवन्ति अन्यथा तु बौद्ध वैदिक शैव सौर वैष्णव शाक्त एतेषां दर्शनानां विन्यासः भवति भगवत्यां पूजा तो एभ्यः दर्शनानां रूपेण दर्शनानाम् अपेक्षातिरीत्वेन भगवती योगिनां हृदये विराजमाना और तत्र भगवत्याः विराजमानायाः त्रिकूटात्मिकायाः चरणयुगले मम जीवः षट्चरणताम् अर्थात् तिरेफभावं भ्रमररूपम् आसाद्य तव चरणयोः चरणयोः लयं प्राप्नोतु इति भगवत्याः सकाशात् प्रार्थ्यते तो गणेश ग्रह नक्षत्र योनि राशि चिदिलासेषु स्वप्रकाशे भास्कर द्विवारम् अस्य आवृत्ति जाता यदि स्मरणा शक्तिरेवि शिवा भिन्नाया तद्रूपं तमेव ललितायाः ललितास भानुमण्डल मध्यस्था कलानाथा कलालापा इत्यादिभिः वन्ये द्वादश सूर्यस्य द्वादश चन्द्रस्य षोडश कला प्रसिद्धाः तो आसां नाथा स्वामिनी इत्यभिसिद्धम् एवं भगवत्याः मुनीनां हृदये भगवती केन रूपेण विराजमाना इत्यस्य लिखितं नाना तन्त्रागमेषु तस्य निरूपणं भिन्नभिन्नतया क्रियते अतिभक्तिस्तोत्रे अवधूतसिद्धेन तीर्थक्रियाव्यसनिनः कमनीषिकावे उत्प्रेक्ष्यतत्त्वमिषि यद्यमे वदन्ति यद्यदमी वदन्ति तत्तत्त्वमेव भवतोऽस्ति न किञ्चिदन्यत् संज्ञासु केवलमयं विविदुषां विवाद तो नाना रूपं महर्षीणाम् अनेक रूपेण मुनीनां साधुभिः योगिभिः स्वस्वदर्शना स्वस्वमन्तव्यानुरूपेण भगवत्याः पृथक् पृथक्तया यद् निरूपणं कृतं तत्संज्ञासु केवलमथ विवादः ये विवादः केवलं नामतः एव न विदुषां विवादः विद्वांसः समन्वयं विच्छन्ति तमेव एकं सद्विप्रा बहुधा विदन्ति इत्यादि इति नादेव अत्र समाहत अनेन समाधानं जायते परतत्त्वस्मरतारो मुनयः और मातृरूपेण मातृतत्त्व विस्मरतारः के भविष्यन्ति इति नामभेदेन सर्वे भक्ताः शक्तिभक्ता एव इति सर्वसम्मतपन्थाः अन्यत्रापि लिखितं सर्वे शाक्ता द्विजा प्रोक्ता न वैष्णान न शाक्ता न च वैष्णवा न सौरा न च वैष्णवा सर्वेपि ब्राह्मणाः
शाक्ता एव भवन्ति, द्विजा शाक्ताः एव भवन्ति, सर्वेपि प्राणिवन्तः संविधियागं सहजं कुर्वन्ति इति शाक्तदर्शनस्य सार्वजनीनत्वं समर्थयत्। प्रकृतो गति वैचित्र्येण मात्रत्वं प्रतिशुद्धातिरेकं सम्प्रवर्धयन् स्तुति नतिरुदभावयति। स्तुतिं स्तुतिनतीन् उद्भावयति। अस्य पञ्चबाहगतशक्तिलक्षणैः अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे। चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सदनं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावासिने। प्रणम्यन्ते स्वामी जरा नारायण। नमो नारायण स्वामी। नारायण नारायण।